यावत् कालम् अस्य 12मः भागः। नातिद्रुतं नातिविलम्बितं जानोः प्रदक्षिणं यावत् क्रियते तावत् कालं भवति। तावत् कालं किं भवति? मात्रा। तो तावत् कालं 12 मात्रा भवति। अस्यैव अर्कमात्रा इति नाम। अयमर्कगुणं कालं कृतश्चित्तव्यवस्थितिः प्राप्नोति धारणा शब्दं धारणा सिद्धिदानता। ये धारणासु सिद्धया भवन्ति। कथं यदि पृथिव्यादिषु धारणा क्रियते तर्हि गुरुत्वं मायाति। अपतत्त्वस्य धारणया योगी जले न निमज्जते। वह्नितत्त्वे धारणा कृते सति योगी वह्निना अदाह्यः भवति। एवं वायव्यतत्त्वे यस्य धारणया स्थूलं सूक्ष्मं योगिनः भवति। शब्दस्य धारणा कृते सति भूतऋतज्ञानं भवति। भूतऋतज्ञानं ज्ञायते? सर्वभूतऋतज्ञानम्। स्वामीचरणः द्विवेदी गुरुवर्यः इदानीं प्रयत्यन्ते। द्विवेदी गुरवः व्यस्ताः भविष्यन्ति। नैव इदानीं प्रयत्यन्ते एड्मिट् कृते सति अत्र आगन्तुं शक्नुमः। ते स्वपन्ति एव अस्माकं कक्षायाम्। अत्र निद्रासमाधिस्थितिर्भवति एतेषाम्। धारणादिसिद्धिदानतः धारणासम्बन्धिनी सिद्धिः तथाभ्यस्यमानो ददाति। धारणासिद्धिः अर्थात धारणासम्बन्धिनी सिद्धिः। धारणायां पृथिव्यप्तेजवायु आकाश इत्यादीनां धारणायां यादृशी सिद्धिर्भवति तादृशी सिद्धिर्भवति। अत एव धारणाव्यपदेशं लभ्यते। अस्य नाम धारणा। धारयति इति धारणा। धार्यते इति वा धारणा। स्थित्यर्थो धारणा शब्दः। इति धारणार्थ सिद्धिर्भवति। धारणार्थ स्थित्यर्थः धारणा शब्दः भवति। स्थित्यर्थः धारणा शब्दः भवति। स्थानार्थोऽप्य उपचारतः। धारणा शब्दस्य स्थितिरप्यर्थः भवति। उपचारः अपि भवति। स्थानं प्राथमिकस्येमा इमानि अनवयादीनि नेतरत्। तो प्राथमिकस्य एव प्रथमः किं भवति? धारणा इत्यस्य अधिकरणरूपेण अनेन अविधीयते। नियतदेशे रतकण्ठादौ चेतसौ धारणाशब्देन उच्यते। उपचारात् तु तिष्ठति अस्मिन् सदा विधया धारणया इति। स्थानम् अधिकरणरूपम् अनेन अभिधीयते। प्राथमिकस्य प्रथमाभ्यासप्रवृत्तस्य आरुरुक्षोः पृथिव्यादीनि पञ्चतत्त्वानि अभ्यासस्य स्थानम्। तत्र आरुरुक्षोः अभ्यासप्रवृत्तस्य ये प्रथमः यद्भवति पृथिव्यादीनि पञ्चतत्त्वानि अभ्यासस्य स्थानं न तु अन्यत् प्रत्यक्षं महदङ्कारादि तत्त्वजातम्। अर्थात् पंचमहाभूतानाम् एव धारणा भवति और सूक्ष्मानां महद अव्यक्त अहंकार त्रिविध अहंकार इत्यादीनां धारणा न भवति। नारायण आचार्यचरणकं लभ्यो नमो नमः। ये भगवान देहल्यां सम्प्राप्तः एवम् आचार्य आगतः। उपलभ्यमान पृथिव्यादि तत्त्वाभ्यास पूर्वस्तु तदभ्यासः सुगम एव इति सर्वयोगशास्त्रेषु उपदेशक्रमः। तो पृथिव्यादि तत्र पृथिवी अपतेज वायु आकाश इत्यादिषु एकैकं कृत्वा तत्र येषाम् अभ्यासपूर्वः यत् अभ्यासः भवति तत् सुगमः भवति। तर्हि एव आदौ एव पृथिवीम् आरभ्य व्यक्तं महत्तत्त्वमहदङ्कार तत्र स्थूले सूक्ष्मे च आहत्य धारणा न क्रियते। केवलं पञ्चतत्त्वानाम् एव धारणा क्रियते इति एतावता अभिप्रेतम्। अतः येषामेव रूपाकृतिप्रयोजन लाञ्छनानि अभिधत्ते। धारणाया कृते कश्चित् अवलम्बनम् अपेक्षते। ध्यानस्य पूर्वं भवति धारणा। तत्र ध्यानम् अपि अत्र ध्येयचिन्तायां चिन्तायापि सविषयत्वं भवत्येव। यस्य
नाम नाम रूप क्रिया विशेषण गुण जाति समवाय इत्यादिभ्यः यत्किमपि विशिष्यते तस्यैव ध्यानं शक्यते अस्मिन् प्रसंगे। अन्यत्र तु प्रत्ययैकतानता ध्यानं, तत्र प्रत्ययैकतानता एव ध्यानं भवति इति पातञ्जलानां मते। आगमिकानां मते ध्यानं भवति तत्तत्त्वानां सविषयाणां तेषां विषयाणां धारणा भवति। अत एव किमपि वक्तव्यं कीदृशी पृथिवी, आपः कीदृशः, तेजः कीदृशं, तत्सर्वं तानि हेमहिमज्योतिः कृष्णस्वच्छानि रूपतः। हेमः पृथिवी, हिमः जलं, ज्योतिः अग्निः, कृष्णः वायुः, स्वच्छः आकाशः। वेद्यर्धमण्डलत्रस्य वृत्तपदमाकृति निपु। वेदी अर्धमण्डलः त्र्यस्य वृत्तपदमाकृति अर्थात वेदी इति चतुष्कोणः। वेदी प्रायशः वेदी इति पदेन चतुष्कोणस्यैव ग्रहणं भवति, अत एव वेदिः चतुष्कोणः। अर्धमण्डलम् अर्धचन्द्राकारं तद्भवति अपां मण्डलं। त्र्यस्त्रं भवति वह्नेरमण्डलं। वृत्तं भवति वायोः मण्डलं। पद्मं भवति आकाशस्य मण्डलम् इत्यपि अस्मिन् ग्रन्थे वैशिष्ट्यं। यत्र किमपि पृच्छ्यते शिवं मणिजी स्वाधीतग्रन्थदिशा पंचमहाभूतानां यद्वा पृथिव्यादीनां मण्डलरूपाणि लिख्यता तत्र एवमेव लेखनीयं। ग्रन्थान्तरे यद् लिखितं तद् लिखित्वा नैव उत्तरिष्यते। वेद्यधर्ममनाचार्य जातं भवन्ति वज्रकला ज्वाला बिन्दुशून्यान्वितानि तो ये मंडलानि प्रोक्तानि येषां चिह्नानि किं? वज्र, पृथिव्यां वज्र अर्थात चतुष्कोण मध्ये वज्र इति चिह्नं भवति। त्रिकोण मध्ये ज्वाला, बिन्दुः बिन्दुशून्यान्वितानि शून्यान्वितं बिन्दुः और आकाशे शून्यान्वितानि षट् लांछ क्वचित्तु पृथिवी पीतसितोज्वल कृष्ण स्वच्छानि संस्थानात् चतुरस्रार्धेन्दु त्रिकोण परिवर्तुल पदमाकाराणि क्रमात् वज्रेण वारिजेन ज्वालया वज्रेण नाम ये वज्र भवति। ये आंग्लभाषायां जेड इति लिख्यते, तस्य नाम भवति वज्रम। वज्रेण लाञ्छितं, वारिजेन कमलेन लाञ्छितं, ज्वालया तत्र ज्वाला करालिनी इति तत्र ज्वाला जिह्वा सदृशं निर्माय तेन लाञ्छितं, बिन्दुना शून्येन लाञ्छितं, स्थैर्यादि अर्थं भवन्ति। तत्र स्थैर्या अर्थं किं? स्थैर्यादिं काठिन्यं, यत् कठिनं स्थैर्यं कठिनं भवति। जले प्रवाहात्मकत्वं भवति और क्वचित् अग्नेः भवति ये तत्र अग्ने भवता केनचित् अधीतं तर्कसंग्रह। स्थैर्यादि अर्थं भवन्ति तत्साधकानि सम्पद्यत इत्यर्थः। तानि बाधकानि अनुवर्तीनि मध्यस्थान्यवगत्य च योगी व्यस्तसमस्तानि विपर्यादिष्टसिद्धये। बाधिकानि अनुवर्तीनि मध्यस्थानि अवगत्य च। तत्र पृथिव्यादीनां मित्रा तत्र पृथिव्याः बाधकः वह्ने वायोर्वाद बाधकः पृथिवी, अपां बाधकः वह्नि, यद्वा वह्निर्बाधकः आपः और वायोः पृथिव्या कठिन्यात् वायोः बाधकः पृथिवी और तत्र जलस्य प्रवहनशीलत्वात् वायोः साधकः जलम् एवं मित्र उदासीन आकाशो अवकाशः आकाशः चतुर्षु उदासीनतया व्याप्तः। योगी व्यस्तसमस्तानि विप्रयात् इष्टसिद्धये। इष्टसिद्ध्यर्थं यष्टि शरीरे यद्वा पंच आहत्य व्यष्टम और एकैकम् आहत्य पृथिव्याः चत्वारि अपां पृथिव्यां पंचगुणवती मही इत्यादि क्रमेण व्यष्टि और समष्टि रूपेण इष्टसिद्धये एतान् विभ्रयात् अर्थात धारणां कुर्यात् हारयेत। पृथिव्यादीनि एव मित्रामित्रमध्यस्थत्वेन व्यस्तसमस्तानि भूत्वा
तेषु कार्येषु इष्टसिद्ध्यर्थं योगी धारयति। कार्येषु इष्टसिद्धे यथा तत्र एका योगेनैव दहेदङ्घा इति श्रीमद्भागवते वर्तते। कस्मिन् तत्त्वे धारणया किं फलं भवति यद्वा तस्य किं नाम भवति संयमेन तत्र धारणा ध्यान एतेषां समाधि एतान् आहत्य संयमः इति नाम भवति। अपतत्त्वे संयमेन पृथ्वीतत्त्वे संयमेन एषां स्थानानि मूलस्वाधिष्ठानं मणिपूरक अनाहत विशुद्धि इत्यादि स्थलेषु चित्तं धारयित्वा धारणां विधाय देशबन्धचित्तस्य धारणा इति पातञ्जलानामपि धारणायाः परिभाषा अत्र सुसङ्गतम्। किन्तु पञ्चतत्त्वात्मकत्वात् योगी तत्तत् कामनाभेदेन तेषु तत्त्वेषु धारणां कुर्यात्। अतः धारणारूप तदफलजिज्ञासया मुनिः प्रश्नयति। धारणारूपो धारणायाः किं रूपं धारणया किं फलं प्राप्यते इति जिज्ञासया मुनिः भरद्वाजः पृच्छति। उपदेशे धारणारूपं ओ भवी मणि त्रिपाठी जी ग्रन्थः वर्तते। जी स्वामिपादाः। 49तमः श्लोकः पठ्यते। क्वदेशे धारणारूपं चिन्तनीयं विपश्चिता किञ्च व्यस्तसमस्ता। तानां फलं ब्रूहि सुरेश्वर हृदि चेतसि विक्षिप्ते धारयेत् क्षितिमर्थवित् जलं पिपासितः कंठे मंदे ग्नौ जठरे नलं प्राणादिवृत्तिसिद्ध्यर्थं हृत्कण्ठादिषु मारुतं विषाद्यभिभवे व्योमतेषु यत्रोपयोगवत्। योगवत् अत्र स्थानानि आदौ स्थानानि एकैकं कृत्वा मुनिना यत् पृष्टं भरद्वाजेन तस्य प्रत्युत्तरं दीयते। क्व देशे स्थानानि क्व सन्ति? हृदये चित्ते हृदये कंठे हृदकंठादिषु और आकाशप्रति श्रोत्रयोर्वा तज्जठरे वा तत्र हृदि चेतसि विक्षिप्ते धारयेत् क्षितिमर्थवित्। फलं किं भो यदानीं चित्तस्य विक्षेपः भवति तदानीं पृथ्वीतत्त्वस्य धारणा क्रियते। तर्हि पृथ्वीतत्त्वं विक्षेपो हि नाम अन्तरायः विघ्नं। विघ्ने विक्षेपे सति एव अध्ययनादौ अनुष्ठानादौ विक्षेपः भवति। तर्हि एव पृथ्वीतत्त्वस्य अधिपति गणेशः आराध्यते। अर्थवित् तत्त्वानाम् अर्थं यः जानाति तादृशः यदा हृदये चित्ते वा विक्षेपः भवति तदानीं क्षितिं धारयेत्। तद् क्षितेः वो भीत्याकारं मध्ये लाञ्छितं पीतवर्णम् और मूल इत्यादि स्थानम् इत्यादि रीत्या धारणां कुर्यात्। यदानीं कण्ठः भवति क्षुत्पिपासा भवति कंठे मंदे जलं पिपासितः कंठे कंठकूपे संयमा क्षुत् निवृत्तिः। तो येषां मते पिपासा निवृत्तिरपि भवति। यद् क्षुत्पिपासे सहैव गच्छतः संगच्छतः सहैव संगच्छेते। जलं पिपासितः कंठे मंदे अगनौ पिपासितः कंठकूपे यदि संयमं करोति तेन मस्य तृन्निवृत्तिर्भवति। अन्यत्र योगशास्त्रेषु तु कंठकूपे काचित् नाडी भवति तस्यां संयमेन तृन्निवृत्तिरपि भवति। जलं पिपासितः कंठे मंदे अगनौ जठरे अनिलम्। तो इदानीम् अग्निमान्द्यं भवति। अग्निर्मान्द्यं यदानीं भवति मंदाग्निः तदानीं जठरे अनल अग्नितत्त्वस्य धारणा करणीया। तो अत्र प्रयोगाः सन्ति। अस्य धारणा कनिष्ठिकयानाभिस्थानं सृष्ट्वा अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् इत्यनेन विमृश्य अपि अग्निः पुनः उद्दीप्यते। क्वचित् भवति सद्योजातं कनिष्ठिकया नाभिं स्पृशन् सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाति भवे वत्समां भवोद्भवाय। ये मंत्रं किं वर्तते भवी भट्टजी? जी स्वामीचरण रुद्र शांताध्याय मध्ये
सद्योजातं प्रपद्यामि सद्योजाताय वै सद्योजाते की मंत्रेण नाभिम अभिमृशन् मंदाग्निः उद्दीप्यते क्वचित् जलम अभिमन्त्य ये ज्वालामालिनी विद्या भवति श्रीविद्या भगवत्या राजराजेश्वर्याः 15 पुत्र्यः सन्ति तासु एका भवति ज्वालामालिनी तस्याः विद्यां स्मृत्वा तस्य तेन जलम अभिमन्त्य यदि पीयते तेनापि भवति किं मंदाग्निः चिकित्स्यते अग्निः पुनः उद्दीप्यते तो प्राणादिवृद्धि सिद्ध्यर्थम यदानीं जठरे मंदाग्निः भवति जठरे अग्न्यात्मकम् अग्नितत्त्वस्य धारणा क्रियते और यदानीं प्राणस्य वृत्तिः सिद्ध्यति प्राणादिवृत्तिसिद्ध्यर्थम हृदकण्ठादिषु मारुतम् यतो हि प्राणः वायुव्यात्मकः भवति अतएव प्राणादिवृत्तिः अस्य सिद्ध्यर्थम यस्य प्राणस्य प्राणपानव्यान समान उदान इत्येतेषां यद्यद् कार्यं यद्यद् व्यापारः तत्तद् व्यापारं सम्पादयितुं तेषु व्यापारेषु प्राणस्य नियोजनार्थं हृदये कण्ठदेशे यतो हृदयम् आरभ्य नाभितः गुह्यम् आरभ्य केषाञ्चित् मते जानुम् आरभ्य नाभिपर्यन्तं भवति जलस्य स्थानं तत्र धारणा क्रियते और नाभिम् आरभ्य हृदयपर्यन्तं भवति वायोः स्थानम् अत्र धारणा क्रियते विषादेव बहवे व्योम तेषु तत्रोपयोगवत् यदानीं विषादी पाथा भवति स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषं तो तदानीं किं करणीयम् आकाशतत्त्वस्य धारणा क्रियते तेषु तत्रोपयोगवत् खं समस्तेषु भूतेषु वारिवायु शिक्षिति वायु अग्नि भूमिपवनो वारिक्षमे अनिलौ मध्यस्तारामिति मित्राणि चतुष्टे युग्मयुष्टता तो एतां मित्र और शत्रु इत्यादि संबंधाग्रे अध्यस्यामः तत्र टीकायां चेतसो यदा विक्षिप्तता स्यात् तत्प्रयोजनज्ञो योगी हृदप्रदेशे पृथिवीं धारणां स्थैर्यं कारित्वेन उक्तां धारयेत् अत्र सर्वेषामपि हृदयादि तत्र क्षितिं हृदि चेतसि विक्षिप्ते चित्ते यदानीं विक्षेपः भवति तदानीं पृथ्वीतत्त्वस्य धारणा हृदये क्रियते स्थैर्यत्वकारित्वेन उक्तं ध्यायेत् हृदये पृथ्वीतत्त्वं यद्वा पृथ्वीतत्त्वस्य अधिष्ठातारं गणनाथं ध्यात्वा विघ्नानि अर्थात् विक्षेप इत्यादि अंतरायाणां निराकरणं भवति दुर्वारया तृषा यदा बाधितः स्यात् तदा वारुणीं धारणां कण्ठे बिभ्रयात् स्पष्टम् आप्यायनार्थं तस्याः प्रोक्तत्वात् तस्याः धारणायाः जाडरस्य अग्निर्मान्दे सति तत् संदुक्षणम् उद्दीपनम् उत्तेजनार्थं जठरे प्रागुक्ताम् आग्नेयीं बध्नीयात् आग्नेयीं धारणाम् इति वाक्यशेषः प्राणादिवृत्तीनां प्रागविहितानां प्रणयनाद्यानां सिद्ध्यर्थं स्वाधीनत्वे सति तत्फलसम्पादकत्वाय पूर्वोक्तेषु एव हृतकण्ठादिषु स्थानेषु वायवीं धारयेत् यतो हि पूर्व हृतकण्ठ इत्यादि हृतकण्ठ भ्रूमध्य एतावता नागत हृतकण्ठ इत्यादि स्थानेषु वायवीं धारणां कुर्यात् दिशोन्माद आकाशतत्त्वस्य व्योमतत्त्वस्य धारणा किमर्थं भवति विषोन्मादमदव्याध्यादि अभिभूयमानस्तु विषेण उन्मादेन व्याधि इत्यादिभिः अभिभूयमानः यदानीं योगी भवति यतो हि समाधिं कुर्वाणानां विघ्नान्यायान्ति वै बलात् योगशास्त्रे लिखितं यदानीं समाधिः क्रियते योगिना तदानीं यतो हि तत्र विघ्नानि आयान्ति वै बलात् विघ्नानां तत्र आक्रमः भवति तो यदानीं विष इत्यादि उन्मादेन वा मदेन वा मदः व्याध्यादिभिः अभिभूयमानः योगी भवति तदानीं हृदयादिषु मध्याद् अन्यतमे स्थाने व्योमधारणाम् आकाशधारणां कुर्यात्
आकाशधारणां वदनीया। यत्र वा विषाद्युपघातवत्यङ्गे तथा धारणाद्युपयोगवत् सप्रयोजनं तस्मिन् धारयेत्। यत्र विषादी अथवा यत्र वा यदि केवलं विषाद्युपघातवती अंगे यस्मिन् अंगे विषादिभिः एक द्विप्रकारा विषा भवन्ति। एक बाह्यस्पर्शादिभ्यः अपि ते विकृतिं कुर्वन्ति। एकम् अशितं जलान् मारयति। स्थावरं जंगमं कृत्रिमं त्रिप्रकारं भवति नवचण्यं। क्यों मुनिजी? स्थावरं जंगमं वापि कृत्रिमं चापि यद्विषम्। स्थावरं भवति यत् ये भवति घृत और मधु इत्यस्य समानमात्रायां सम्मिश्र्य तद्भवति स्थावरं विषम्। जंगमं वृश्चिक कीट वृश्चिक सर्प लूता इत्यादीनां। और कृत्रिमं विषः यत् औषधि रसायनादीनां तत्तदनुपातेन कृत्रिमं विषं भवति। तो एभ्यः उपघातवति अंगे तेन यस्मिन् अंगे विषस्य संपर्कः भवति तत्र यथा सर्पदंशादिभिः वृश्चिकदंशादिभिः यस्मिन् अंगे उपघातः भवति तत्र धारणा क्रियते। आकाशतत्त्वस्य धारणया सप्रयोजन तस्मिन् धारये। योगिभ्यः भागवतरीत्या योगेनैव दहेदम्भः अर्थात पाप्मा उपद्रवाणां योगेनैव प्रशमः क्रियते। तत्कृते अन्य किमपि चिकित्सा न क्रियते। नो चेत् तस्मिन् चिकित्सादिवशात् कश्चित् भूय एव विक्षेपः स्यात् चिकित्स्यमानस्य योगिनः तत्र वृत्तिनिष्ठा वा वीयेत। अतएव योगिनः योगाङ्गान् एव अनुसृत्य विघ्नानां निराकरणं क्रियते। व्याधयः चिकित्स्यन्ते। तत्पिपासा इत्यादीनां निवर्तनं क्रियते। शोभनं जी मणि त्रिपाठी जी गता। इदानीं परस्परं येषां पृथिव्यादीनां मध्यस्था हरिमित्रत्वं विविचयन् सर्वाधारणत्वम् आकाशस्य तावत् प्रथमविधातुम् आह। ये धारणा पृथ्वी तत्वम् आरभ्य भवति विक्षेपादि निवृत्त्यर्थम्। मध्यस्थ अरिमित्रत्वानां विवेचनार्थम् आकाशः सर्वादौ आकाशः उदासीनः अवकाशः चतुर्षु चतुर्णां व्याप्नोति। चतुर्षु व्याप्तः भवति। अतएव सर्वादौ आकाशः निरूप्यते। खं समस्तेषु भूतेषु वारिवायु क्षिति। ओ वरी जी जी ये निर्गत जिवा मैत्री पठ्यतां पठ्य वार्यग्नि भूमि पवनो वारिक्षमे अनिलानिलौ मध्यस्थाराति मित्राणि चतुष्के युग्म युग्मशः परिज्ञायेति मतिमान् योज्येतिष्ठसिद्धये। अस्य को अर्थः खं समस्तेषु भूतेषु चतुर्षु पंचषु आकाशः व्याप्नोति व्याप्तः। वारिवायु क्षिति वायु अग्नि भूमि पवनो वायु अग्निं व्याप्नोति पवनः वारिक्ष में अनलानिलौ मध्यस्था रातिमित्राणि मध्यस्थः वायुरग्निः भूमि पवन वारिक्ष में वारी पृथ्वी और धरणी अनलः वायु अनलौ अनलः अग्निः अनिलौ वायु। तो एतेषां युग्मशः कृत्वा चतुर्णां मध्यस्थ हरि अराति मित्राणि इति निर्णयः भवति। मतिमान् योगी एतान् परिज्ञाय कस्य तत् कस्य कः शत्रुः कः मित्रः कः उदासीनः इति सम्यक् ज्ञात्वा इष्टसिद्धये एतान् योजयेत्। आकाशस्तावत् व्यापकत्वात् अन्तर्वर्तित्वेन सर्वेषाम् अवकाशदायित्वेन मित्रमेषां ज्ञेयः। पत्र उदासीनः इति नास्ति अस्मिन् ग्रन्थे किन्तु मित्रः आकाशः सर्वेषां मित्रः। वारिवायु क्षितिः इति आदेः चतुष्कत्रयादेः एकस्मिन् चतुष्के यथाक्रमं युग्मयुग्मशः इति द्वयं क्रमात् मध्यस्थ
अराति मित्राणि एतानि बोधप्यानि। वारिवायु मित्राणि, शिखक्षरी मध्यस्थ और किमासीत् इत्यादेः चतुष्कत्रयादेः। वारिवायु, शिखक्षिति और शिखक्षितिः और शिखक्षितिः वायु आकाश, वायु आकाशः आकाश पृथ्वी। तो एतेषां मध्यस्थ अराति मित्राणि एतानि बोधप्यानि। तथा ही वायुवायु क्षितिक्षिति इत्यादि चतुष्के जलपवनौ क्षित्याग्नयोश्च परस्परं न मित्रत्वं न तु शत्रुत्वं न शत्रुत्वम् इति मध्यस्थत्वं। मध्यस्थत्वम् औदासीक्। येषां बोधव्यं वायुअग्नि भूमि पवनौ इत्यत्रापि मध्यमचतुष्के बाध्यबाधकभावेन परस्परं येषां चतुर्णाम् अवस्थितिः इति अरातित्वं शत्रुता। तत्र बाध्यबाधकभावे सति भूमि पवनयोः भूमि स्थिर धैर्यम् इच्छति, पवनं पवने गतिर्भवति, वायुः अग्निम् उत्दीपयति। तो एवं वायु अग्नि इति यत्र भवति मैत्री मित्रत्वम् और भूमि पवनयोः भवति शत्रुत्वम् और एतेषां बाध्यबाधकत्वे सति अरातित्वम्। वारिक्षमयनिलानिलत्वात् इत्यत्र द्वितीयम् अस्मिश्चतुष्के भूमिजलयोर्वायुवगन्योश्च अन्योन्यपोषपोषकत्वात् मित्रत्वम्। इत्येवं परिज्ञाय बुद्ध्वा प्राज्ञो योगी तथा साधकत्वेन बाधकत्वेन वा यथा अवसरम् इष्टं सिद्ध्यर्थं एतान् प्रयुञ्जीत। तो यदा साधकत्वेन एतेषां किं कुर्यात्, एतेषां मित्र अराति इत्यादीनां बाधकत्वं भवति, मित्रस्य साधकत्वं भवति, मध्यस्थस्य न तु साधकत्वं न बाधकत्वं। तो एवं विज्ञाय पूर्वमेव विज्ञाय यथा अवसरम् इष्टसिद्ध्यर्थम् एतान् प्रयुञ्जीत। तो अथ विद्यापादान्तर्गत प्रत्ययादि विचार प्रकरणे प्राणादिवायूनां स्वरूपोक्तौ उक्तौ इति यदुक्तः तत् प्राणादिवृत्तीनां स्थानं साधारणं फलं तु ज्ञातुं मुनिः प्रश्नयति। इदानीं मुनिः भरद्वाजः प्राणादीनां किं स्वरूपं कुत्र चेत् एतेषां स्थानं भवति इति ज्ञातुं प्रश्नयति। अर्थात् ईश्वरं पृच्छति। स्थानं यद्यस्य धारणे जयफलं वाच्यशेषं पत्या स्कन्धान्तरेरितं इति युक्तं ततः प्राणादिवृत्तीनां कानि प्राणादिवृत्तीनां स्थानान्यस्मिन् शरीरके जितासुतासु किं च स्यात् इति ब्रूहि सुरोत्तमा। ये प्राणादिवृत्तीनां स्थानानि अस्मिन् शरीरे कानि सन्ति, क्व प्राणानां स्थानं क्व वर्तते, और एतेषां प्राणान् विजित्य निग्रहं कृत्वा विजित्य किं च स्यात् किं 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 सिद्ध्यति किं फलं प्राप्यते तत्सर्वम् अस्माकं कृते ब्रूहि यस्वरोत्तमः। अर्थात् इन्द्रः यद्वा अत्र ईश्वरः अस्य पूर्वम् ईश्वरः मृगरूपं धृत्वा सिंहरूपेण ईश्वरः एतानुपदिशति स्म। अस्मिन् सुरोत्तमा इति इन्द्रश्च तत्र स्थितः। इन्द्र भरद्वाजयोर्संवादः अपि अस्मिन् ग्रन्थे वर्तते। अस्य पूर्वतरे भागे किमस्ति इति स्पष्टं नास्ति, किन्तु सुरोत्तमा इति इत्यनेन आदरे वीप्सायां सुरोत्तमा इति भगवान् मृगेन्द्रः स्यात् यद्वा इन्द्रः। अत्र टीकाकर्तुः मते इन्द्र एव अस्माकं भवति इति भगवन् इन्द्र हे इन्द्र अस्माकम् आचक्ष्व। व्यापकस्य आत्मनस्तत् कृतम् अव्यापकत्वम् अतिअल्पत्वं कुत्सितत्वं वा द्योतयितुं कः प्रत्ययः। शरीरके तो शरीरे यतो हि प्राणः शरीरं व्याप्नोति प्राणः अतएव व्यापकत्वात्। आत्मनः तत्कृतम् अव्यापकत्वं तो आत्मनः आत्मानम् उपेक्ष्य प्राणस्य व्यापकत्वम् ईषत् संकुचितं वर्तते। आत्मा चिदात्मा
सर्वं शरीरं प्राणदेहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमस्त्वहमिति भ्रान्ता भ्रशंवादिनः। तो अस्य व्याप्तिव्यापकतारतम्ये प्राणस्य व्याप्त्या आत्मनः तत्कृतम् अव्यापकत्वम् अत्यल्पत्वं कुत्सितत्वं वा द्योतयितुं कप्रत्ययः। प्राणस्य आत्मानम् अपेक्ष्य शरीरस्य प्राणम् अपेक्ष्य कुत्सितत्वं तुच्छत्वव्यपेक्षया कप्रत्ययः। अथ उत्तरं तो भगवान् ब्रवीति इन्द्रः तस्य हृन्नाभ्युरः कण्ठपृष्ठदेशेषु धारणात् जयप्रणयनादीनां वृत्तीनां योगिनो भवेत्। तस्य प्राणवायोः हृदये नाभि उरः कंठ पृष्ठदेशे धारणात् जयः प्रणयनादीनां तस्य योगी वृत्तीनां योगिनो भवेत्। प्रागुक्तस्य प्राणविरूपतया स्थितस्य वायो हृदयादि पृष्ठान्तेषु पंचेषु स्थानेषु रोधनात् प्रणयनाद्यानां प्राणिवृत्तीनां प्रणयनं किं तत्र प्रापणार्थक भवति अनधातु अण तत्र प्र उपसर्गे सति प्राणः अप इत्युपसर्गे सति अपानः और वि उपसर्गे सति व्यानः उत उपसर्गेण उदानः और सम उपसर्गेण समानः। तो उपसर्ग भेदेन एक एव प्राणवायुः पंचसु स्थानेषु प्रणयनाद्यानां प्रणयन प्रा इति ऊर्ध्वं नेते प्राणः अपानः प्रत्यगस्यति मध्ये वामन आसीनः विश्वे देवा उपासते मध्ये वामनमासीनं विश्वे देवा उपासते इत्यादिवत् ये नसि प्राणः गुदि अपानः ये किं श्लोक संग्रह श्लोक किं वर्तते शर्मा महाभाग हृदि प्राणो गुदे पानः समानो नाभिमण्डले उदानः कण्ठदेशे स्यात् व्यानः सर्वशरीरगः। सर्वशरीरगः। तो अत्र एतेषां तत्तत्स्थाने हृदयि गुदि नाभि कंठ सर्वशरीरे व्यापकत्वं व्यापकत्वपेक्षया उक्तं प्राणादिरूपतया प्रणयनाद्यानां प्रणयनं येषां यद् व्यापारः ऊर्ध्वनयनम् अधः नयनं व्यापनम् इत्यादि उपसर्गभेदेन एकस्यैव प्राणस्य पञ्चवृत्तयः जायन्ते। तो एतेषां प्राणानां जयः प्राणायामः भवति पृथक्। प्राणायामः ये यत् यामः भवति पीडनेन यथा प्राणायामः भवति यथा दुष्टश्वादीनां निग्रहः क्रियते तद्वदेव प्राणायामेन प्राणस्य प्राणायामेन प्राणस्य आयमनं भवति प्राणस्य आयमनं भवति। किन्तु प्राणस्य पंचवृत्तीनां प्राणपान व्यानुदान समानादीनां हृदये कंठे नाभौ और पृष्ठे येषु स्थानेषु एतेषां जयः भवति। हृदये नाभि उरः कंठ पृष्ठदेशेषु धारणा। तो कुत्र मन्ये एवं अस्य योजना भविष्यति। हृदये प्राणस्य नाभौ अपानस्य और उरः इति स्थाने व्यानस्य कंठे उदानस्य पृष्ठे समानस्य एवं पंचस्थानेषु प्राणस्य पंचवृत्तीनां धारणया प्राणादिवृत्तीनां जयः भवति। तो ईदृशेन जयेन किं सिद्ध्यति जित प्राणयनो धत्ते स्वेच्छया देहमात्मनः यस्य प्रणयनः विजितम् अर्थात प्राणस्य वृत्तीनां संचारः येन विजितं नाम येन तत्र वशीकृतं तस्य स्वेच्छया देह आत्मनः देहं धत्ते जितापनयनोष्णाति ष्टकृताति जहाति न विजितोन्नयनेति वाग्वशित्वादिकान् गुण। तो स्वेच्छया आत्मनः देहं धत्ते। योगीषु तस्य तावदेव चिरम् इह विवतस्य संविलीयन्ते प्राणाः। उपनिषत्सु अपि अस्यैव अर्थात ये आगमवाक्यम् उपनिषत् प्रक्रियाम् अनुसृत्य एव भगवता मृगेन्द्रेण इन्द्रेण वा प्रणीतम्।
प्राणेन प्राणस्य तत्तद्वृत्तिम् अवलम्ब्य किं भवति जितापनयनोष्णाति इदानीम् अपनयः अपानं विजित्य अश्नाति अश्नाति शकृदादि जहाति न तो इदानीम् उन्नयनम् अभ्येति जहाति न यस्य स्पष्टम् अर्थः स्पष्टं नास्ति जिता प्रणयनाख्या प्राणवृत्तिर्येन स एवं विधो योगी यावदुचि स्वेच्छया स्वदेहं धारयेत् इति प्रणयनस्य जीवनरूपत्वेन उक्तत्वात् जितात्व अपनयनाख्या अपानवृत्तिर्येन स तादृगविधो योगी अश्नन्नपि निर्मलदेहो भवति अपानजयार्थी विनमूत्रादिमलभावेन नास्य पापा पानाशनादि परिणमति अपितु रसधातुभावेनैव अतः शकृदादिमलोज्झितस्य एव एष सम्पद्यते तो प्राण अपान जयस्य फलं भवति यत् स अश्नन्नपि तस्य मलभावेन तस्य विकृतिर्न भवति नास्य पानाशनादि परिणमति अपितु रसधातुभावेन योगी यत्किमपि अश्नाति तत् शरीरे उपनिषत्सु भवति अन्नं वसितं सौम्य त्रिधा विभजति ये छान्दोग्ये वर्तते एवम् आचार्य। स्थूलं किट्टं भवति और सूक्ष्म मांसं भवति और सूक्ष्मतमं भवति मन एवमेव आपः अपि स्थूलतमः मूत्रं भवति मध्यमः अंशः असर्ग भवति और सूक्ष्मतमः अंशः भवति प्राणः एवमेव घृतादि तेजसम् अपि तत् स्थूलं सूक्ष्मं मज्जा भवति अणीयांसः अंशः भवति वाक् तो एवं रसधातुभावेन तत् परिणमति अतः शकृदादि मलोज्झित एव एष सम्पद्यते क्वचित् अन्यत्रापि इदानीं योगिनः कुण्डलिनी शक्तिः जागर्ति तस्य बल सकृत् इत्यादि भावः दीर्घशङ्का मूत्र इत्यादीनाम् अतीव स्वल्पत्वं भवति यतोहि यत्किमपि अश्नीयते तत् प्राणसंयमात् प्राणस्य यत्किमपि कार्यं भवति तत्र जरणादिकं तत्सर्वं रसधातुभावेन अशितं अन्नं परिणामयत् सर्वदेहिनां हि रसमलधातुभावेन अन्नपरिणतिर्भवति विजिता चोन्नयनाख्यो दानवृत्ति येन असौ अलौकिक एतावता उदानस्य विजयफलम् उदानविजयस्य फलम् येन उदानवृत्तिः विजिता उदानवृत्तिः भवति हृदय नाभि पुरः कंठ पृष्ठ इत्यादि स्थानेषु भवति पंचानां तत्र उदानः भविष्यति उरः स्थाने उन्नयनाख्योदानवृत्तिरेन विजिता अलौकिक कवित्व वक्तृत्व रूप वाक् स्वातंत्र्य प्रहृदीन् गुणान् प्राप्नोति उदानवृत्तेः विजयेन तस्य अलौकिक कवित्वं यद् लौकिकानां कवित्वं तु छन्दः शास्त्र अलङ्कार शास्त्रादि अध्ययनपूर्वकं भवति अलौकिकं कवित्वं भवति एषु असत्स्वपि यस्य कमनीय कवयिता शक्तिः स्फुरिता तस्य अलौकिक कवित्व यदवा अलौकिक कवित्वं पारमार्थिकं योगस्य अध्यात्मकस्य गूढरहस्य विषयिणी कवितृत्वशक्तिः तस्य योगिनः स्फुरति वक्तृत्वं रूपवाक् स्वातन्त्र्यप्रभृतीनि गुणान् प्राप्नोति क्व उदानजयेन उदानवृत्तेः जयेन समानवृत्तिजयस्य किं फलं जरावर्जितः कस्य वलि पलित ये धवलिमा केशानां श्वेतिमा इत्यादि लक्षणानि न भवन्ति येन समानवायुः विजिता जरावर्जितः सर्वं सः स्ववशदेहो भवति सर्वं सः तत्र वज्रादिकाठिन्यं तस्य शरीरे बहु पुष्टिकरं भवति और सर्वदा
स्ववशदेहो भवति। देहे यत्किमपि भवति तत्सङ्कल्पेनैव तस्य तत्सर्वं चालयितुं तस्य सामर्थ्यं जन्यते। सम्पूर्णं देहे यत्किमपि विद्यते, षट्चक्राणि, नाडीजालः, सप्तधातवः, एतेषां प्रवर्धने तस्य योगिनः इच्छाशक्ति प्रेरणेनैव तस्य योगिनः सामर्थ्यं जायते, समानवृत्ति जायते। विनमनाख्ये च ज्ञानवृत्ति व्यापारे कृतजयः स्वेच्छया वपुषि विहरति। तो ज्ञानवृत्तिः विनमनं भवति, विनमनं नामयति। यथा वायुः तिरश्चीनं याति तेन विनमनं। तो विनमन नामधेये ज्ञानवृत्ति व्यापारे यदानीं योगी तस्य विनमनवृत्तिरूपे ज्ञानवृत्तिव्यापारं यदा योगी विजयति, जयं प्राप्नोति, तस्य स्वेच्छया वपुषि विहरति। स्वेच्छया तस्य कायव्यूह निर्माणादि सामर्थ्यं जन्यते और वपुषि विहरति। तत्र तत्तत् शरीरं निर्माय तेभ्यः शरीरेभ्यः स योगी सुखं मोदते। ब्रह्मरन्ध्रेण श्रवणछिद्रादिना वा मरुत्प्रेरणात् आकर्षणादौ शक्तः स्यादित्यर्थः। अपरः ज्ञानवृत्तिजयेन किं भवति, ब्रह्मरन्ध्रं प्राप्नोति। ब्रह्मरन्ध्रेण श्रवणकर्णछिद्रादिना तत्र व्यानवायोः प्रेरणम् आकर्षणं तथा व्यानवायुं निस्सार्य पुनः आकृष्य तस्य सतु योगी समर्थः भवति। तथा कर्दमजलकण्टकाद्युपविष्टस्यापि तैः असम्पर्को अनाश्रयरूपः। ये उदानजयेन, अत्र योगशास्त्रे तु उदानजयस्य फलं शरीरे कण्टकादिकण्टकशय्यादिषु आसीनः शयानः अभियोगी कण्टकेभ्यः न विद्यते, तद्भवति उदानजय। किन्तु अत्र आगमप्रसङ्गे कर्दम जल कण्टकादि उपविष्टः, एषु उपविष्टः अपि योगी तैः असम्पर्कः अनाश्रयरूपः, तेभ्यः योगी न विद्यते। अविनश्वरं चास्य बलं जायते। एवम् आनुषङ्गिकप्रश्नप्रतिवचनानन्तरं प्रकृतम् अभिधीयते। धारणा द्वादशत्यानं दिव्यालोकप्रवर्तितं समाधिरणिमादीनां द्वादशैतानि कारणम्। ये पूर्वं द्वादश यत्रोक्तं, द्वादश मात्रात्मका या ये त्रुटिः या यद् मात्रा भवति, द्वादश किं द्वादश निमेषात्मिका, अष्टौ निमेषः लवः, द्वादशसगरवैः कुम्भकैः धारणापूर्वम् उक्तं, ताश्च द्वादश ध्यानं गेयम्। द्वादश धारणया एकं ध्यानं भवति। द्वादश ध्यानेन एका समाधिर्भवति। तच्च दिव्यामलौकिकम् अलौकप्रवृत्तिं प्रकाशादिविभूतिं ददाति इति दिव्यालोकप्रवृत्तमिदम् इति तदभ्यासस्य फलं मुक्तम्। एतानि च द्वादश ध्यानानि समाधिरिच्यते। अत्र द्वादश ध्यानानि, द्वादश तत्र अक्षरादीनां ध्यानं न, द्वादशमात्रात्मकं ध्यानं, द्वादशमात्रापर्यन्तं ध्यानं कृते सपि एकसमाधिर्भवति। स्पष्टं जातं भोबीजी? न जातं? जी स्वामितः किञ्चित् किञ्चित् स्पष्टं भवति। तो अत्र द्वादशकुम्भकेन किं भवति, एकः प्रत्याहारः, द्वादशप्रत्याहारेण एका धारणा, द्वादशधारणाभिः एकं ध्यानम्, एकेन द्वादशध्यानेन एकसमाधिर्भवति। तो द्वादश गुणितं कृत्वा एवम् उत्तरोत्तर अन्तरङ्गयोगे प्रवेश आरोहः भवति। सतु अनिमादि दिव्यसिद्धिकारणम्। एतेन किं भविष्यति, द्वादशकुम्भकेन यदि एकवारं ते धारणा प्रत्याहारः भवति, द्वादशप्रत्याहारेण धारणा भवति, द्वादशधारणाभिः एकं ध्यानं भवति, द्वादशध्यानेन एका समाधिर्भवति। तया समाधि इत्यनेन किं सिद्ध्यति, सतु समाधिः अणिमादि दिव्यसिद्धिकारणम्। तेन अणिमा लघिमा महिमा इति प्रवर्षितु भुक्ति इच्छा प्राप्ति सर्वकाम सिद्धि इत्यात्मकम् इत्यादीनि भवन्ति। अभ्यस्त एवं विद समाधिर् अणिमात्याविर्भावः। एवं यः
द्वादश द्वादश इति उत्तरोत्तरम् अन्तरङ्गभूमिकासु यः योगी आरोहति द्वादश द्वादश कृत्वा तस्य अणिमादिसिद्धीनाम् एतेषाम् आविर्भावः भवति। यतो हि योगिनः अत्र सिद्धीनाम् अनादरः नास्ति। ते समाधौ उपसर्गे व्युत् उपसर्ग उते समाधौ उपसर्गा व्युत्थाने सिद्धया तत् इह अत्र न भवति। यतो हि अत्र आगमिकानां मते ये सिद्धिमिच्छन्ति ते एवं धारणया सिद्धिमपि प्राप्नुवन्तु। ये सिद्ध्यादिभ्यः निर्विण्णाः अर्थात् एकान्ततः विरक्ताः सन्ति ते साक्षात् कैवल्यं यद्वा सप्रकाशात्मनः शिवस्य स्वात्मा भावेन अभ्युपगमः शक्नुवन्ति। ततोपि शिवस्य या काचन सिद्धयः सन्ति ता च योगिनः अंजसैव भवति इति आगमिकानां योग पातञ्जलयोगदर्शनात् किञ्चित् भेदः वर्तते तच्च स्पष्टतया ज्ञातव्यम्। समभ्यस्यन्नवाप्नोति गुणानुक्तानन्तरं तो प्राणायामं विनाप्येव वश्यात्मा चेतसि यस्य उत्तरोत्तर भूमिकासु समारूढ़ योगी अतस्तनीयानां भूमिकानां विनापि यतो हि तेषां समाहारः जायते। द्वादश प्राणायामानां क्व भवति समाहारः प्रत्याहारे प्रत्याहाराणां समाधानं जायते धारणायां धारणायाः समाधानं भवति ध्याने द्वादश मात्रा अवधिकध्यानस्य समाधानम् अस्य समाहारः समाधौ जायते। तो एवं यः उत्तरोत्तर भूमिकासु आरूढ़ः तस्य अधोधः प्राणायामादि इत्यादि भूमिकानाम् अपेक्षा नावशिष्यते। अतएव उक्तं प्राणायामं विनाप्येवं वश्यात्मा चेतसि स्थितः समभ्यस्यन्नवाप्नोति गुणानुक्तान् अनन्तरम्। तो यह एवमनेन प्रकारेण आत्मनि नित्ययुक्ततया वश्यात्मा योगी बिना प्राणायामेन क्वचिदपि देशे कृतनिरोधायां चित्तवृत्तौ स्थित एव तदभ्यस्यन् स आनन्तरेण एतान् उक्तान् गुणान् अणिमादीन् लभते। अतः यद्यदवस्तु यथोदिष्टं क्रमयोगः प्रपद्यते तस्य तस्यात् व्यक्तिः तद्व्याप्ति विषया भवेत्। तत् कथं भवति प्राणायामादि विना अपि या समाहित चित्तेन अर्थात चित्तव्रियेषां चित्तादिवश्यं येन सम्पादितं तस्य अणिमादिलाभः गुणानां लाभः कथं भवति अस्य स्वाध्यायः श्वः भविष्यति। सक ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने। आचार्य चरण कमले अनुं तावत् प्रपञ्चसारः श्वाद्येष्यामः। प्रणम्यन्ते नमस्ते स्वामी च नरो Buenas. ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने। नारायण चरण कमले नमस्ते स्वामी। Buenas.